ओम श्री गुरुभ्यो नमः श्री गणेशाय नमः हरि ओम सहस्रशीर्षा पुरुषः सहस्राख्य सहस्रपात स भूमिं सर्वतः स्मृत्वते तिष्ठदशाङ्गुलं पुरुषैवेदं सर्वं यद्भूतं यच्च भाव्यम् उतामृततुषेशानुजदन्नेनातिरोहत्येतावानस्य महिमा तु ज्यायं च पुरुषपादस्य विश्वाभूतानि त्रिपादस्यमृतं दिवि त्रिपादुर्धौ दितिपुरुषः पादस्येह भवत्पुनः ततो विश्वं व्यक्रामश्चासननशने अभिततो विराट जायत विराजो अधिपूरुषः स जातोऽतिरीचितपश्चाद्धूमतो पुरः तस्माद्यज्ञश्च बहुतसंवृतं पुरुषराज्यं पशुतां चक्रिवायव्यानारण्यग्रम्याश्च तस्माद्यज्ञश्च बहुतरुचः सामानि जज्ञिरे छन्दागुंसि जगिरे तस्मादजायत तस्मादजायन्त जेगचो भयादतः गावोह जज्ञिरे तस्मात् जावयः तं यज्ञं बर्हिप्रोघ्यन् पुरुषं जातमग्रतः तेन देवा यजन्त सद्या ऋषयश्च जजतपुरुषं व्यदधुः कतिधाव्य कल्पयन् मुखं किमशत किं बाहु किमुरुपाद उच्यते ब्राह्मणस्य मुखमासित बाहु राजन्यकुरुतः उरुतजस्य जदवैश्य पद्भ्यागं शूद्रो जायत चन्द्रमा मनसो जातो चक्षुः सूर्यो जायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासितन्तरिक्षं शिश्नोतु समवर्तत पद्भ्यां भूमिदिशश्रोत्रान् तथा लोकाकल्पयन् जतपुरुषेण हविषादेव जज्ञमतन्मतवसन्तोष्यासिदज्यं ग्रीष्म इद्मः शरद्धवी सप्तास्यासन्न परिधय स्त्रीः सप्तसमिधः कृताः देवा यदिगन्तनाभद्रन् पुरुषं पशुं जज्ञेन जगमयजन्त देवा हस्तानि धर्माणि प्रथमान्यासन्नः तेहनाकं महिमानः सचन्त तत्र पूर्वे सद्याः सन्ति देवाः अद्भ्यः संवृतपृथिविरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्नमर्तस्य देवतमजानमग्रे वेदाहमेतं पुरुषमहान्तमादित्यवर्णं तमसः पुरस्तात् त्वमेव विदित्वातिमृत्युमेति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन्नतस्तु भुवनानि विश्वा जो देवेभ्यो तपति जो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमरुचाय ब्रह्मये रुचं ब्रह्मं जनयन्तो देवाग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्यात् तस्य देवासन्नसे श्रीश्चते लक्ष्मीशपत्न्याहोरात्रपार्श्वे नक्षत्राणि रूपमसिन्नो व्यातं विष्णुनिशानं महिषाणं सर्वलोकं महिषाणः ओम स्वस्ति नो इंद्र वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पयो खधेषु पयो दिव्यन्तरिक्षे पयोधाः पयस्पति प्रदिशः सन्तु मह्यं ओम विष्णोरराटमसि विष्णोः स्नप्तेस्तु विष्णुः शिवरसि विष्णु ध्रुवसि वैष्णवमसि विष्णुवेत्वा ओम अग्निदेवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता आदित्य देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवता इंद्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवत भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यान् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्मं शान्तिः सर्वगुं शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधि ओम शान्ति शान्ति शान्तिः सुशान्तिर्भवतु सर्वारिष्टशान्ति भवतु कालहर दुःखहर कंटकहर हर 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 महादेव पार्वतीपतये नमः।